मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शरणं प्रपद्ये। जय सोमनाथ। गुजरात प्रदेशस्य वेरावल नगरे भगवतः श्री सोमनाथस्य सानिध्ये अयं श्री सोमनाथ संस्कृत विश्वविद्यालयः स्थितो विद्यते। अस्य श्री सोमनाथ संस्कृत विश्वविद्यालयस्य ध्येयवाक्यं विद्यते पूर्णता गौरवाय। अस्मिन् संस्कृत विश्वविद्यालये विनोद कुमार झा नामधेयोऽहं व्याकरण विभागे आचार्यपदे कार्यरतः अस्मि। अस्मिन् विश्वविद्यालये नैके प्रकल्पाः प्रचलन्ति। तेषु नैकेषु प्रकल्पेषु एकः अन्यतमः प्रकल्पः विद्यते शास्त्र परिचय प्रकल्पः। अस्मिन् शास्त्र परिचय प्रकल्पे अहं भवतां समक्षं समासस्य परिचयं स्वीकृत्य उपस्थितोऽस्मि। समासस्य परिचयः भवेत्, ततः पूर्वं मनसि एकः प्रश्नः समुदेति यत् समासस्य कीदृशं महत्त्वं विद्यते, समासस्य का उपयोगिता विद्यते संस्कृत छात्राणां जीवने। यदि समासस्य ज्ञानं न स्यात् तर्हि संस्कृत छात्राणां कृते का हानिः विद्यते। यदि एतादृशः प्रश्नः भवतां मनसि समुदेति तर्हि अत्र अहं वक्तुम् इच्छामि यत् यथा सन्धेहमहत्त्वं विद्यते संस्कृत छात्राणां कृते संस्कृतं पठितुं, तेनैव प्रकारेण समासस्यापि महत्त्वं विद्यते। यदि भवान् संस्कृतस्य छात्रः अस्ति तर्हि यावत्पर्यन्तं भवतः सन्देहज्ञानं नास्ति तावत्पर्यन्तं भवान् संस्कृतं पठितुं न शक्नोति। संस्कृतं सम्यक् प्रकारेण भवान् पठेत्। संस्कृत ग्रंथेषु यानि वाक्यानि सन्ति तेषु वाक्येषु यत् पदं विद्यते तस्य पदस्य सम्यक् प्रकारेण ज्ञानं भवेत्। किं पदं कुतः आरब्धं भवति, कुत्र पर्यन्तं गच्छति, अस्य ज्ञानाय सन्देहज्ञानं परमावश्यकं विद्यते। यदि सन्देहज्ञानं नास्ति तर्हि पदस्य ज्ञानं कर्तुं भवान् असमर्थो भविष्यति। उदाहरणरूपेण अहम् एकं पदं वदामि। यथा अहं विनोदोऽस्मि। विनोदोऽस्मि अत्र पदद्वयं विद्यते, किन्तु विनोदः अस्मि अत्र सन्धिकारणेन एकं पदं समुत्पन्नं विनोदोऽस्मि। यदि विनोदोऽस्मि अत्र कियन्ति पदानि सन्ति, किं पदं कुतः आरब्धं भवति, कुत्र पर्यन्तं गच्छति,
अस्य ज्ञानं भवतः नास्ति। विनोदोऽस्मि इति पदम् अन्वेष्टुं यदि शब्दकोशं भवान् पश्यति तर्हि तस्मिन् शब्दकोशे इदं पदं मिलितुं न शक्नोति। यतोहि अत्र पदद्वयस्य समन्वयः विद्यते। अत्र एकं पदं विद्यते विनोदः, द्वितीयं पदं विद्यते क्रियापदम् अस्मि, तथा च अत्र सन्धिकारणात् विनोदोऽस्मि इति संजातम्। यदि सन्धेः ज्ञानं नास्ति तर्हि भवान् विचलितः भविष्यति। वाक्यस्य ज्ञानं कर्तुं भवान् असमर्थः भविष्यति। अतः यथा संस्कृत छात्राणां कृते सन्धिज्ञानस्य महत्त्वं वर्तते तथैव समासस्यापि महत्त्वं विद्यते। सर्वेषु संस्कृतग्रन्थेषु यानि वाक्यानि सन्ति तेषु वाक्येषु यानि पदानि विद्यन्ते तेषु पदेषु न सर्वत्र किन्तु अनेकेषु स्थलेषु अनेकेषु पदेषु समासः विद्यते एव। यदि समासस्य ज्ञानं सम्यक् प्रकारेण भवतः नास्ति तर्हि कदाचित् अर्थस्य स्थाने अनर्थो भवितुं शक्नोति। उदाहरणरूपेण अहम् एकम् उदाहरणं वच्मि। उदाहरणं विद्यते अनुत्तमम्। अनुत्तमं पदे द्वौ समासौ भवितुं शक्नुतः। तत्र प्रथमः समासः अस्ति नैतत्पुरुषः समासः। यदि अस्मिन् पदे नैतत्पुरुषः समासः स्वीक्रियते तर्हि अनुत्तमं पदस्य अर्थः भवति न उत्तमम् इति अनुत्तमम्। अर्थात् यत् भोजनम् उत्तमं नास्ति तत् भोजनम् अस्ति अनुत्तमम्। यत् भोजनं भोक्तव्यं नास्ति तत् भोजनं विद्यते अनुत्तमम्। किन्तु यदि अनुत्तमम् इति पदे नैतत्पुरुष समासम् अस्वीकृत्य बहुव्रीहिः समासः स्वीक्रियते तर्हि अनुत्तमं पदस्य अर्थः भवति सर्वोत्तमम्। बहुव्रीहि समासे स्वीकृते सति अनुत्तमं पदस्य विग्रहवाक्यं भवति नास्ति उत्तमं यस्माद् इति अनुत्तमम्, अर्थात् सर्वोत्तमं। भोजनं कीदृशम् अस्ति? सर्वोत्तमं भोजनम् अस्ति। ध्यानं ददातु। एकस्मिन् स्थले भोजनम् एतादृशं विद्यते यत् भोक्तव्यं नास्ति, यत् अनुत्तमं विद्यते। किन्तु द्वितीयक्षणे यदा बहुव्रीहि समासः स्वीक्रियते तर्हि तदेव भोजनं सर्वोत्तमं भवति, अनुत्तमं भवति। एवं प्रकारेण वयं पश्यामः यत् एकस्यैव पदस्य भिन्नभिन्नः अर्थः भवति। अतः कस्य पदस्य कीदृशः अर्थः विद्यते, कस्मिन् पदे कीदृशः समासः विद्यते, समासस्य अर्थः कथं भवति, कुत्र कीदृशः विग्रहः भवति, एतत् सर्वं ज्ञातुं समासस्य महत्त्वम् आवश्यकं विद्यते। अतः समासस्य ज्ञानम् अस्माभिः निश्चितरूपेण कर्तव्यम्। इदानीम् अहं द्वितीयम् उदाहरणं प्रस्तुतं करोमि भवतां समक्षम्। एतत् उदाहरणम् अतीव प्रसिद्धम् उदाहरणं विद्यते। उदाहरणम् अस्ति रामेश्वरः। ध्यानं ददातु। रामेश्वरः
इत्यस्मिन् पदे यदि षष्ठी तत्पुरुषः समासः स्वीक्रियते तर्हि रामेश्वर पदस्य अर्थः भवति रामस्य ईश्वरः इति रामेश्वरः। रामेश्वर पदे षष्ठी तत्पुरुष समासः यदि स्वीक्रियते तर्हि रामः भक्तः भवति तथा रामस्य कश्चन ईश्वरः भवति। यह ईश्वरः भगवान् महादेवः विद्यते। ध्यानं ददातु, यदि तत्पुरुषः समासः स्वीक्रियते तर्हि रामः भक्तः भवति, तस्य ईश्वरः कश्चन अन्यः महादेवो भवति। यदि अत्र बहुव्रीहि समासः स्वीक्रियते तर्हि रामेश्वर पदस्य अर्थः भवति रामः ईश्वरः यस्य सः रामेश्वरः। बहुव्रीहि समासे स्वीकृते यः रामः पूर्वं भक्तः विद्यते सः रामः इदानीम् ईश्वरः भवति तथा अन्यः कश्चन भक्तः भवति। कदाचित् महादेवः भक्तो भवितुं शक्नोति। तो रामः ईश्वरः यस्य सः रामेश्वरः, कदाचित् भगवान् शिवः। बहुव्रीहि समासे स्वीकृते सति रामः एव ईश्वरः भवति। यदि रामेश्वर पदे कर्मधारयः समासः स्वीक्रियते तर्हि रामेश्वर पदस्य अर्थः भवति रामश्चासौ ईश्वरः इति रामेश्वरः। अर्थात् यः रामः विद्यते स एव ईश्वरः अस्ति, यः ईश्वरः विद्यते स एव रामः विद्यते। अर्थात् उभयोः पदयोः समानः एव अर्थः भवति, भिन्नता न भवति, उभयोः पदयोः अर्थे समानता आगच्छति। तो ध्यानं ददातु, पदं तु एकम् एव विद्यते रामेश्वरः, किन्तु तत्र समासभेदेन अर्थे भिन्नता समागच्छति। तो कुत्र कीदृशः अर्थः स्वीकर्तव्यः, कुत्र कीदृशः समासः विद्यते, कस्मिन् समासे कीदृशः अर्थः भवति, एतत् सर्वं ज्ञातुं समासस्य ज्ञानम् आवश्यकम् एव नहीं, अपितु परमावश्यकं विद्यते। अतः अहं भवतां समक्षं समास इति विषयं स्वीकृत्य समुपस्थितोऽस्मि। इदानीं समासस्य का परिभाषा विद्यते अस्मिन् विषये यदा वयं विचारं कुर्मः तर्हि प्राप्नुमः यत्र शमसनं समासः। शमसनम् एव समासः विद्यते। समासः इत्यत्र सम उपसर्गः अस्ति, क्षेपणार्थकः असु धातु विद्यते, अयं धातु दिवादिगणीयः विद्यते, तथा भावे अर्थे भावे इति सूत्रेण घञ् प्रत्ययः क्रियते। अनन्तरं व्याकरण संबंधीनि अभीष्टानि कार्याणि भवन्ति, यस्मात् कारणात् समास इति पदस्य सिद्धिर्जायते। समासस्य परिभाषा विद्यते शमसनम्। शमसनम् अर्थात् संक्षेपीकरणम्। संक्षेपीकरणम् एव समासः विद्यते। संक्षेपीकरणं बहूनां वस्तूनां भवितुं शक्नोति। संक्षेपीकरणं वाक्यस्य भवितुं शक्नोति, संक्षेपीकरणं पदस्य भवितुं शक्नोति, संक्षेपीकरणं पैराग्राफ इत्यस्य अर्थात् वाक्यसमूहस्य भवितुं शक्नोति। संक्षेपीकरणं बहूनां वस्तूनां भवितुं शक्नोति, किन्तु बहूनां वस्तूनां संक्षेपीकरणं समासो भवितुं न शक्नोति। अयं संक्षेपीकरणं व्याकरणे पृथक् रूपेण स्वीक्रियते। अत्र व्याकरणशास्त्रे संक्षेपीकरणं पदसंबंधी संक्षेपीकरणं स्वीक्रियते। तस्मात् कारणात् समासः अस्मिन् व्याकरणशास्त्रे
योगरूढ़ं पदं विद्यते पारिभाषिकं पदं विद्यते। अस्मिन् व्याकरणशास्त्रे यदा पदद्वयस्य मेलनं भवति ततोऽधिकानां पदानां मेलनं भवति यदा तदा समासः कथ्यते। पदद्वयस्य स्थाने अथवा ततोऽधिकानां पदानां स्थाने यदा एकं पदम् अस्माभिः स्वीक्रियते तदा समासः इति कथ्यते। समासस्य प्रक्रियायां पूर्वं लौकिक विग्रहवाक्यस्य प्रदर्शनं भवति, ततः पूर्वं तदनन्तरम् अलौकिक विग्रहवाक्यस्य प्रदर्शनं भवति, तदनन्तरं केनचित् सूत्रेण समासः क्रियते, समासानन्तरं कृत्यधिसमासाश्च इति सूत्रेण प्रातिपदिक संज्ञा भवति। प्रातिपदिक संज्ञानन्तरं सुपो धातु प्रातिपदिकयोः इति सूत्रेण प्रातिपदिकावयवयोः सुपोः अथवा प्रातिपदिकावयवानां सुपां लुक् भवति। तदनन्तरं भूतपूर्वं प्रातिपदिकं मत्वा पुनः विभक्त्युत्पत्तिर्जायते, तस्य स्थाने अभिष्टं कार्यं भवति। तदनन्तरं समस्तपदस्य अस्माभिः लाभः क्रियते। अतएव उक्तं विद्यते पदानां लुप्यते यत्र प्रायः स्वाह स्वाह विभक्तयः पुनरेकपदीभावः समास उच्यते तदा। अर्थात समासात् पूर्वं पदस्य अग्रे या विभक्ति भवति, याः विभक्तयः भवन्ति, तासां विभक्तीनां लोपः क्रियते। तदनन्तरं भूतपूर्वं प्रातिपदिकं मत्वा पुनः विभक्त्युत्पत्तिर्भवति। तथा च नवीनम् एकं पदम् अस्माभिः स्वीक्रियते। एवं प्रकारेण समासस्य प्रक्रिया भवति। इदानीं समासस्य किं प्रयोजनं विद्यते अस्मिन् विषये शास्त्रे लिखितम् अस्ति। एकपद्यम् एकस्वर्यञ्च। समासानन्तरम् अस्माभिः एकं पदं स्वीक्रियते। समासात् पूर्वं पदद्वयं भवति, द्वे पदे भवतः अथवा बहूनि पदानि भवन्ति, किन्तु तत्र समासानन्तरम् अस्माभिः एकं पदं स्वीक्रियते। यथा गंगाजलम्। गंगाजलम् इति समस्तं पदं विद्यते, किन्तु समासात् पूर्वम् अत्र पदद्वयम् अस्ति। एकं पदं गंगा इति पदं विद्यते, द्वितीयं पदं विद्यते जलम्। उभयोर्मध्ये यदा षष्ठी तत्पुरुषः समासः भवति तदा गंगायाः जलम् इत्यस्य स्थाने अस्माभिः गंगाजलम् इति एकं पदं स्वीक्रियते। एवं प्रकारेण कथयितुं शक्यते यत् एकपदस्य निर्माणम्, एकपदस्य लाभः पदद्वयस्य स्थाने अथवा बहूनां पदानां स्थाने समासः कथ्यते। पुनश्च द्वितीयं प्रयोजनं वर्तते समासस्य एकस्वर्यम्। एकस्वर्यम् अर्थात् यदा पदद्वयस्य स्थाने एकं पदम् आगच्छति अथवा बहूनां पदानां स्थाने एकं पदम् आगच्छति तदा तस्य एकस्य पदस्य स्वरोऽपि एकः एव भवति, न तु स्वरद्वयम् अथवा अनेके स्वराः। इदानीम् अस्माभिः स्वीकृतं समासस्य परिभाषा शमसनं समासः, किन्तु अत्र मतभेदोऽपि विद्यते। केचन विद्वांसः कथयन्ति यत् समस्यते एकीक्रियते प्रयोक्तृभिः इति समासः। अर्थात प्रयोक्तृद्वारा यदा एकीक्रियते समास माध्यमेन तर्हि तत् एकीकरणं समासः भवति। अत्र समस्यते
एकीक्रियते प्रयोक्तिभिः इति समासः अत्र सम उपसर्गपूर्वकात् अस धातोः कर्मणि अर्थे घञ् प्रत्ययः विद्यते। अयं घञ् प्रत्ययः अकर्तरि चकारके संज्ञायाम् इति सूत्रेण कर्मणि अर्थे भवति। किन्तु केचन जनाः कथयन्ति यत् घञ् प्रत्ययः कर्मणि अर्थे तु भवति एव, किन्तु अयं घञ् प्रत्ययः बाहुल्यकात् भवति, तस्मात् कारणात् अयं घञ् प्रत्ययः कर्तरि अर्थेपि भवितुं शक्नोति। तस्मात् कारणात् समासपदस्य परिभाषा एवं प्रकारेण स्वीक्रियते कैश्चित् विद्वद्भिः। समस्यते एकत्री भवति अर्थात एकपदी भवति इति समासः। अत्र घञ् प्रत्ययः कर्तरि अर्थे वर्तते। यदा अस्माभिः कर्मणि अर्थे घञ् प्रत्ययः क्रियते अथवा कर्तरि अर्थे घञ् प्रत्ययः क्रियते तदा समसनं समासः इत्यत्र भावप्रत्ययान्तः विग्रहः इष्टः नास्ति। अयं मतभेदः वर्तते समासस्य परिभाषा विषये। इदानीं लघुसिद्धान्तकौमुद्याः समासस्य प्रारम्भे समासप्रकरणस्य आरम्भे समासस्य भेदविषये उल्लिखितः विद्यते। समासः पंचधा अर्थात समासस्य पंचभेदाः सन्ति। तेषु पंचसु भेदेषु प्रथमः समासः अस्ति केवल समासः। केवल समासस्य परिभाषा विषये लिख्यते विशेष संज्ञा विनिर्मुक्तः केवल समासः अर्थात यस्य समासस्य कश्चन नाम विशेषः नास्ति स समासः भवति केवल समासः। केवल समासः सः सुपा इति सूत्रेण भवति मुख्य रूपेण यथा लघुसिद्धान्तकौमुद्याम् उल्लिखितं विद्यते। लघुसिद्धान्तकौमुद्यां केवल समासं कर्तुम् एकं वार्तिकम् अपि उपलभ्यते। तद् वार्तिकम् अस्ति इवेन समासो विभक्त्य लोपश्च। सः सुपा इति सूत्रेण यस्मिन् उदाहरणे समासः भवति तत् उदाहरणं विद्यते भूतपूर्वः। तथा च इवेन समासो विभक्त्य लोपश्च इति सूत्रेण इति वार्तिकेन यस्मिन् उदाहरणे समासः भवति तत् उदाहरणम् अस्ति वागर्था वीरु। इदानीं द्वितीयः क्रमः वर्तते अव्ययीभावसमासस्य। अव्ययीभावसमासस्य परिभाषायां लिख्यते प्रायेण पूर्वपदार्थ प्रधानः अव्ययीभावः द्वितीयः अर्थात यस्मिन् समासे पूर्वपदस्य अर्थः प्रधानतां प्राप्नोति सः समासः भवति अव्ययीभावः समासः। अस्मिन् विषये अहं किञ्चित् क्षणानन्तरं विशदरूपेण वदिष्यामि। ततः पूर्वम् अस्य समासस्य एका या अन्या परिभाषा विद्यते तस्मिन् विषये वक्तुम् इच्छामि। अनव्ययम् अव्ययं भवति इति अव्ययीभावः अर्थात यस्मिन् समासे अनव्ययम् अपि अव्ययं भवति सः समासः भवति अव्ययीभावः। उदाहरणरूपेण उपकृष्णम् इति स्वीकर्तुं शक्यते। उपकृष्णम् इत्यत्र यथा वयं जानीमः यत् उप इति अव्ययपदं विद्यते। वयं जानीमः यत् उप इति उपसर्गः विद्यते, किन्तु उप इति अव्ययम् अपि विद्यते। किन्तु कृष्णः इति पदम् अव्ययपदं नास्ति। किन्तु यदा उपकृष्णम् इत्यत्र
समासः भवति, अव्ययीभावः समासः भवति, तदा कृष्णः इति पदं यत् अव्ययं नास्ति, अनव्ययं वर्तते, तदपि पदम् अव्ययं भवति। अर्थात उपकृष्णम् इति संपूर्णं पदम् अव्ययं भवति। एवं प्रकारेण अनव्ययम् अव्ययं भवति यस्मिन् समासे सः समासः अव्ययीभावः समासः इति या परिभाषा विद्यते सा परिभाषापि अव्ययीभावसमासस्य समीचीना विद्यते। अनन्तरं द्वितीया या परिभाषा विद्यते अव्ययीभावसमासस्य, तदनुरोधेन यस्मिन् समासे पूर्वपदार्थस्य प्रधानता भवति सः समासः भवति अव्ययीभावः समासः। इदानीं मनसि जिज्ञासा भवति यत् प्रधानस्य का परिभाषा अस्ति, किं नाम प्रधानत्वम्। तर्हि अत्र अस्माभिः ज्ञातव्यं यत् प्रधानत्वं नाम यस्य पदार्थस्य अग्रिम पदार्थे अथवा क्रियायाम् अन्वयो भवति सः पदार्थः भवति प्रधानः पदार्थः। उदाहरणरूपेण वयं स्वीकुर्मः अधिहरि। ध्यानं ददातु। अधिहरि इत्यस्मिन् उदाहरणे अधि इति अव्ययपदं विद्यते। अधि इति अव्ययपदस्य हिंदी भाषायाम् अर्थः विद्यते मे, तथा हरिपदस्य अर्थः विद्यते हरि। एवं प्रकारेण अधिहरि शब्दस्य अर्थः भवति हिंदी भाषायां हरि मे। पुनः वदामि, अधिहरि इत्यत्र अधिपदस्य अर्थः विद्यते मे, हरिपदस्य अर्थः अस्ति हरि, तथा अधिहरिपदस्य अर्थः भवति हिंदी भाषायां हरि मे। इदानीम् अहं वाक्यं वदामि। अधिहरि अनेके गुणाः सन्ति। अधिहरि अनन्ताः गुणाः सन्ति। ध्यानं ददातु। अत्र हिंदी भाषायाम् अधिहरि अनेके गुणाः सन्ति अस्य वाक्यस्य अर्थः विद्यते हरि में अनेक गुण हैं, तथा अधिहरि अनन्ताः गुणाः सन्ति अस्य संस्कृत वाक्यस्य हिंदी भाषायाम् अर्थः विद्यते हरि में अनंत गुण हैं। ध्यानं ददातु। हरिपदस्य अधिपदस्य यः अर्थः विद्यते मे, तस्य अन्वयः भवति अनेक पदार्थेन सह अथवा अनंत पदार्थेन सह। अधिपदस्य यः अर्थः विद्यते मे, तस्य अनेक पदार्थेन सह अथवा अनंत पदार्थेन सह अन्वयो भवति। तस्मात् कारणात् मे पदार्थे अधिपदार्थे मे इति प्रधानता आगच्छति। यतो हि मया उक्तं यस्य पदार्थस्य अन्यस्मिन् पदार्थे अथवा क्रियायाम् अन्वयः भवति सः पदार्थः भवति प्रधान पदार्थः। अत्र हरिपदार्थस्य मे इत्यस्य अनेक पदार्थेन अथवा अनंत पदार्थेन सह अन्वयो भवति। तस्मात् कारणात् मे इति पदार्थः प्रधानः। मे इति पदार्थः कस्य पदस्य अर्थः? अधिहरि अधिपदस्य अर्थः। तस्मात् कारणात् अधिपदार्थे आगच्छति प्रधानता। इदानीं ध्यानं ददातु। अधिहरि इत्यत्र यः पूर्वपदार्थः विद्यते अधि, तत्रार्थे आगच्छति प्रधानता। अधिहरि इत्यस्मिन् पदे अधिहरि अधि इति पूर्वपदम् अस्ति, हरि इति उत्तरपदम् अस्ति।
पूर्वपदार्थस्य पूर्वपदार्थे प्रधानता विद्यते, पूर्वपदार्थस्य प्रधानता अस्ति। तस्मात् कारणात् यदि कोऽपि पृच्छति अधिहरि इत्यस्मिन् पदे कः समासः अस्ति तर्हि निसंकोचपूर्वकम् अस्माभिः वक्तुं शक्यते यत् अधिहरि इत्यस्मिन् पदे अव्ययीभावः समासः अस्ति। द्वितीयम् उदाहरणं विद्यते उपकृष्णम्। ध्यानं ददातु। उपकृष्णम् इति पदस्य अर्थः विद्यते हिंदी भाषायां कृष्ण के समीप। कृष्ण पदस्य अर्थः अस्ति कृष्णः, उपपदस्य अर्थः अस्ति समीप। एवं प्रकारेण उपकृष्ण पदस्य अर्थः भवति कृष्ण के समीप। कृष्णस्य उपकृष्णं शिवः विद्यते, अर्थात कृष्ण के समीप में शिव हैं। ध्यानं ददातु। अत्र शिव पदार्थः शिव विद्यते, महादेवः विद्यते, तथा उपपदार्थः विद्यते समीप। समीप पदार्थस्य शिव पदार्थेन सह अन्वयः भवति। तस्मात् कारणात् समीप पदार्थे आगच्छति प्राधान्यम्, अर्थात समीप पदार्थः प्रधानः विद्यते, यतोहि समीप पदार्थस्य शिव पदार्थेन सह अन्वयो जायते। तथा च समीप पदार्थः उपकृष्णम् इत्यत्र कस्य पदस्य अर्थः, उपपदस्य अर्थः अथवा कृष्णपदस्य अर्थः विचारे सति ज्ञानं भवति यत् उपपदस्य अर्थः समीपं विद्यते, यतोहि कृष्णपदस्य अर्थः अस्ति कृष्णः। एवं प्रकारेण उपपदार्थे प्राधान्यम् आगच्छति। उपकृष्णम् इत्यत्र पूर्वपदं किम् अस्ति, किम् अस्ति उत्तरपदम्। उपपदम् अस्ति पूर्वपदं, कृष्णपदम् अस्ति उत्तरपदम्। तथा च पूर्वपदार्थे अस्ति प्राधान्यं। तस्मात् कारणात् निसंकोच रूपेण वयं वक्तुं शक्नुमः यत् उपकृष्णम् इत्यत्र अव्ययीभावः समासः विद्यते। पुनश्च अव्ययीभावसमासस्य परिभाषायां लिख्यते यत् प्रायेण पूर्वपदार्थ प्रधानः अव्ययीभावः, अर्थात अव्ययीभावसमासे पूर्वपदार्थस्य प्रधानता तु भवति किन्तु प्रायः भवति। सर्वत्र एतादृशी स्थिति न भवति। कदाचित् अन्य पदार्थस्य अथवा उत्तर पदार्थस्यापि प्रधानता भवति। उदाहरण रूपेण लोहित गंगम, उन्मत्त गंगम। ध्यानं ददातु। उन्मत्त गंगम इति शब्दस्य अर्थः विद्यते उन्मत्ता गंगा यत्र इति उन्मत्त गंगम। ध्यानं ददातु। उन्मत्ता गंगा यत्र प्रवहति तत् स्थानं विद्यते उन्मत्त गंगम। लोहिता गंगा यत्र यस्मिन् स्थाने तत् स्थानं विद्यते लोहित गंगम। ध्यानं ददातु। अत्र न तु लोहित पदार्थस्य प्रधानता विद्यते नैव गंगा पदार्थस्य प्रधानता विद्यते, अपितु समस्यमान पदातिरिक्तं यत् लोहित गंगम पदं विद्यते तस्य यः अर्थः विद्यते स्थान विशेषः तत्र गच्छति प्रधानता। एवमेव उन्मत्त गंगम इत्यत्र न तु उन्मत्त पदार्थः प्रधानः विद्यते नैव गंगा पदार्थः प्रधानः विद्यते, अपितु समस्यमान पदातिरिक्तं यत् उन्मत्त गंगम पदं विद्यते तस्य यः अर्थः विद्यते स्थान विशेषः तस्य प्रधानता विद्यते। किन्तु उन्मत्त गंगम लोहित गंगम इत्यत्र अस्ति अव्ययीभावः समासः। अत्र समासः भवति अन्य पदार्थे च संज्ञायां। तस्मात् कारणात् अव्ययीभाव समासस्य परिभाषायां उल्लिखितं विद्यते प्रायेण
पूर्व पदार्थ प्रधानः अव्ययी भावः। अर्थात प्रायः यस्मिन् समासे पूर्व पदार्थस्य प्रधानता भवति सः समासः भवति अव्ययी भावः समासः। इदानीं द्वितीयम् उदाहरणं विद्यते शाकप्रति। शाकस्य लेशः इति शाकप्रति। ध्यानं ददातु। शाकस्य शाकप्रति लवणं शाकस्य लेशः इति शाक भोजने शाकप्रति विद्यते। भोजने शाकप्रति विद्यते अर्थात हिंदी भाषायां भोजन में सब्जी का अभाव है। ध्यानं ददातु। शाकप्रति इत्यस्मिन् पदे शाक पदस्य अर्थः विद्यते सब्जी, प्रतिपदार्थस्य अर्थः विद्यते अभाव, कम। यदा वयं वाक्यं वदामः भोजन में सब्जी का अभाव है, भोजन में सब्जी का अभाव है। ध्यानं ददातु। अत्र हिंदी भाषायां क्रियापदं विद्यते है। तेन है इति क्रियापदेन सह कस्य अन्वयः भवति? शाकस्य अन्वयः भवति अथवा अभावस्य अन्वयः भवति? ध्यानं ददातु। भोजन में सब्जी का अभाव है। अत्र है इति क्रियापदेन सह अभावस्य अन्वयः भवति। तस्मात् कारणात् कस्मिन् पदार्थे विद्यते प्रधानता? अभाव पदार्थे अस्ति प्रधानता, न तु शाक पदार्थे अस्ति प्रधानता। शाकप्रति इत्यत्र अभावः कस्य पदस्य अर्थः? प्रतिपदस्य अर्थः। सब्जी कस्य पदस्य अर्थः? शाक पदस्य अर्थः सब्जी। तर्हि अन्वयः भवति है इति पदेन सह अभावस्य, सः अभावः अर्थः प्रतिशब्दस्य विद्यते। तस्मात् कारणात् उत्तर पदार्थे गच्छति प्रधानता। तस्मात् कारणात् अत्र शाकप्रति इत्यस्मिन् उदाहरणे अव्ययी भावः समासः भवितुं न शक्नोति, किन्तु शाकप्रति इत्यस्मिन् उदाहरणे अस्ति अव्ययी भावः समासः। तस्मात् अव्ययी भाव समासस्य परिभाषायाम् उच्यते प्रायेण पूर्व पदार्थ प्रधानः अव्ययी भावः समासः भवति। तृतीयः समासः विद्यते तत्पुरुषः समासः। अस्य समासस्य परिभाषा विद्यते प्रायेण उत्तर पदार्थ प्रधानः तत्पुरुषः तृतीयः। यस्मिन् समासे उत्तर पदार्थस्य प्रधानता भवति सः समासः भवति तत्पुरुषः समासः। अस्य समासस्य उदाहरणं विद्यते कृष्णश्रितः। कृष्णं श्रितः इति कृष्णश्रितः। हिंदी भाषायां अस्य अर्थः भवति कृष्ण के ऊपर आश्रित। अहम कृष्णश्रितः अस्मि, मैं कृष्ण के ऊपर आश्रित हूँ। ध्यानं ददातु। है इति क्रियापदेन सह कस्य अन्वयः भवति? आश्रित पदस्य अन्वयः भवति। कृष्णश्रितः इत्यत्र आश्रित इति अर्थः कस्य पदस्य अस्ति? श्रित पदस्य अर्थः अस्ति। यतोहि कृष्ण पदस्य अर्थः विद्यते कृष्ण, श्रित पदस्य अर्थः विद्यते आश्रित। कृष्ण के ऊपर आश्रित है अस्मिन् वाक्ये है इति क्रियापदेन आश्रित पदस्य अन्वयः भवति। तस्मात् कारणात् आश्रित पदार्थे अस्ति प्राधान्यम्। तथा च आश्रित इति अर्थः श्रित पदस्य अर्थः विद्यते। कृष्णश्रितः इत्यत्र श्रित इति पदम् उत्तर पदं विद्यते। अत्र उत्तर पदार्थस्य प्राधान्य कारणात् कृष्णश्रितः इत्यत्र कः समासः इति प्रश्ने सति अस्माभिः निसंकोच रूपेण वक्तुं शक्यते यत् कृष्णश्रितः इत्यत्र तत्पुरुषः समासः विद्यते। द्वितीयम् उदाहरणम् अस्ति दुःखातीतः। दुःखम् अतीतः इति दुःखातीतः। अहं
दुःखातीतः अस्मि, मैं दुख को पार कर चुका हूँ। ध्यानं ददातु। अत्र हा इति क्रियापदेन सह कस्य अन्वयः भवति? अतीत पदार्थस्य अन्वयः भवति। अतीत पदार्थः कस्य पदस्य अर्थः? अतीत पदस्य अर्थः। दुख पदस्य अर्थः दुःखम। अतीत पदार्थस्य अर्थः पार किया हुआ। तो पार किया हुआ इति पदार्थस्य अन्वयः हा इति क्रियापदेन स भवति। पार किया हुआ इति अर्थः अतीत पदार्थस्य अस्ति। तस्मात् कारणात् अतीत पदार्थे अस्ति प्राधान्यम। दुःखातीतः इत्यत्र अतीत पदम उत्तर पदम विद्यते, तस्य अतीत पदस्य अर्थे प्राधान्य कारणात् दुःखातीतः इत्यत्र यदि कोऽपि प्रश्नं करोति यत् अत्र दुःखातीतः इत्यस्मिन् पदे कः समासः, तर्हि निस्संकोचरूपेण वक्तुं शक्यते यत् दुःखातीतः इत्यत्र तत्पुरुषः समासः विद्यते। किन्तु अत्रापि तत्पुरुष समासस्य परिभाषायां लिख्यते प्रायेण उत्तर पदार्थ प्रधानः तत्पुरुषः तृतीयः। अर्थात तत्पुरुष समासेपि प्रायेण उत्तर पदार्थस्य प्रधानता भवति, सर्वत्र उत्तर पदार्थस्य प्रधानता न भवति, कदाचित् अन्य पदार्थस्यापि प्रधानता स्वीक्रियते। यथा अर्धपिप्पली, पिप्पल्याः अर्धम इति अर्धपिप्पली। अत्र अस्मिन् स्थले अर्धपिप्पली विद्यते, अर्थात पिप्पल्याः अर्धम अत्र अस्ति। ध्यानं ददातु। यहाँ चीटी का आधा है, अत्र अर्धपिप्पली विद्यते, यहाँ चीटी का आधा है। ध्यानं ददातु। अत्र हा इति क्रियापदेन सह कस्य अन्वयः भवति? आधा इत्यर्थस्य अन्वयः भवति। तर्हि प्राधान्यं कुत्र गच्छति? आधा इत्यस्मिन् अर्थे प्राधान्यं गच्छति। अर्धपिप्पली इत्यत्र आधा इति अर्थः कस्य पदस्य अस्ति? अर्धपदस्य अस्ति अथवा पिप्पली पदस्य अस्ति? अर्धपदस्य अस्ति। यतोहि पिप्पली पदस्य अर्थः विद्यते चींटी तथा अर्धपदस्य अर्थः विद्यते आधा। अर्धपदार्थस्य हा इति क्रियापदेन सह अन्वय कारणात् तत्र गच्छति प्रधानता। तो ध्यानं ददातु। अत्र अर्धपदार्थे प्रधानता तु विद्यते, तस्मात् कारणात् अर्धपिप्पली इत्यत्र पूर्वपदार्थस्य प्राधान्यकारणात् अत्र अव्ययीभावः समासः स्यात्, किन्तु अत्र विद्यते तत्पुरुषः समासः। तस्मात् कारणात् तत्पुरुष समासस्य परिभाषायाम् उच्यते प्रायेण उत्तर पदार्थ प्रधानः तत्पुरुषः तृतीयः। इदानीं तत्पुरुषस्य एव एकः अन्यः भेदः विद्यते कर्मधारयः। कर्मधारय समासे समस्यमाने पदे समाना विभक्ति भवति तथा च समानं वचनं भवति। यथा वयं जानीमः यत् कस्मिंश्चित् अपि समस्तपदे न्यूनातिन्यूनं पदद्वयं भवति। तत्पुरुष समासे पदद्वये समाना विभक्ति समानञ्च पदं भवति। उदाहरण रूपेण नीलघट, नीलश्चासौ घटः इति नीलघट। नीलघट इत्यस्मिन् पदे पदद्वयं वर्तते। प्रथमं पदम् अस्ति नीलः, द्वितीयं पदं विद्यते घटः। नीलसु घटसु। ध्यानं ददातु। नील इति पदं प्रथमा विभक्तौ एकवचने अस्ति, तथा च द्वितीयं पदं घटपदम् अपि प्रथमा विभक्तौ एकवचने अस्ति। तो यत्र समान विभक्तौ समान वचने स्थितस्य पदद्वयस्य समासः भवति, तत्र भवति कर्मधारयः समासः। एवमेव द्वितीयम् उदाहरणं विद्यते नीलोत्पलं।
नीलञ्च तत् उत्पलम् इति नीलोत्पलम्। अत्रापि ध्यानं ददातु। नील इति पदं प्रथमाविभक्तौ एकवचने अस्ति, तथा च उत्पल इति पदम् अपि प्रथमाविभक्तौ एकवचने अस्ति। अतः अनयोः पदयोः यदा समासः क्रियते तर्हि सः समासः भवति कर्मधारयः समासः। कर्मधारय समासस्य भेदः द्विगु विद्यते। यत्र समान विभक्तिकस्य समान वचनकस्य समासः तु भवति, किन्तु पूर्वपदं संख्यावाचकं भवति, यत्र तत्र भवति कर्मधारयस्य भेदः द्विगु समासः। यथा पंचगंगम, पंचानां गंगानां समाहारः इति पंचगंगम। ध्यानं ददातु। पंचन आम गंगा आम। अत्र पंचन इति शब्दः षष्ठी विभक्तौ बहुवचने अस्ति। गंगा इत्यपि पदं षष्ठी विभक्तौ बहुवचने अस्ति, किन्तु पंचन इति पदं संख्यावाचकं पदं विद्यते। अतः पंचानां गंगानां समाहारः इति पंचगंगम यदा समासः क्रियते तर्हि तस्मिन् पंचगंग इति पदे यदि कोऽपि पृच्छति अत्र कः समासः, तर्हि अस्माभिः वक्तव्यं यत् अत्र द्विगुः समासः विद्यते। द्वितीयम् उदाहरणं विद्यते त्रिफला त्रिलोकी। त्रयाणां फलानां समाहारः इति त्रिफला, त्रयाणां लोकानां समाहारः इति त्रिलोकी। अत्र यद्यपि समाहारस्य प्राधान्यं विद्यते, समाहारे नपुंसकलिङ्गम् एकवचनं भवति, तथापि अत्र एकं विशिष्टं वार्तिकं वर्तते। अकारान्तोत्तरपद द्विगुः स्त्रियाम् इष्टः, तेन वार्तिकेन अत्र स्त्रीलिङ्गो जायते। चतुर्थः समासः विद्यते बहुव्रीहि समासः। अस्य समासस्य परिभाषा विद्यते प्रायेण अन्य पदार्थ प्रधानः बहुव्रीहि, अर्थात यस्मिन् समासे अन्य पदार्थस्य प्रधानता भवति सः समासः भवति बहुव्रीहि समासः। उदाहरणम् अस्ति पीताम्बरः। पीतं पीतानि अम्बराणि यस्य सः पीताम्बरः। ध्यानं ददातु। अत्र अन्यपदेन कस्य ग्रहणं भवति। ध्यानं ददातु। समस्य मानानां पदानां मध्ये यदा समासः भवति तथा समासानन्तरं यस्य पदस्य प्राप्तिः भवति तत्पदं भवति अन्यपदं, तथा च अन्यपदस्य अर्थः भवति अन्यपदार्थः। तो पीतानि अम्बराणि यस्य सः पीताम्बरः, अर्थात यस्य जनस्य अथवा यस्य भगवतः अम्बराणि पीतानि सन्ति सः जनः सः भगवान् पीताम्बरः विद्यते। अस्मिन् उदाहरणे न तु पीतपदार्थस्य प्राधान्यं विद्यते, नैव अम्बरपदार्थस्य प्राधान्यं विद्यते, अपि तु पीताम्बरपदार्थस्य प्राधान्यं विद्यते। अस्मिन् उदाहरणे पीतपदम् अन्यत् पदं समस्यमानं पदं विद्यते, अम्बरपदम् अपि समस्यमानं पदं विद्यते। उभयोः मध्ये यदा समासः क्रियते तर्हि पीताम्बर इति पदस्य लाभो भवति, तस्मात् उच्यते पीताम्बर इति पदम् अन्यत् पदं विद्यते, अन्य पदं विद्यते, तस्य अर्थः विद्यते अन्य पदार्थः। यदि अस्माभिः उच्यते पीताम्बरः गच्छति, अर्थात भगवान विष्णु गच्छति, तर्हि अत्र ध्यानं दातव्यं। गच्छति इति पदस्य यः अर्थः विद्यते जाता है, तेन सह कस्य अन्वयः भवति? भगवतः विष्णोः अन्वयः भवति। तस्मात् कारणात् प्राधान्यं कुत्र वर्तते? भगवती विष्णु विद्यते। भगवान विष्णुः कस्य पदस्य अर्थः? पीताम्बर पदस्य अर्थः। तस्मात् कारणात् अत्र पीताम्बर इति पदे पीताम्बरः इति पदे अस्ति प्राधान्यं, यः पीताम्बरः इति पदं विद्यते अन्य पदं। तस्मात् कारणात् पीताम्बरः
एवमेव लंबोदरः एवमेव नीलकंठः इत्यादिषु उदाहरणेषु कः समासः इति प्रश्ने सति उत्तरं विद्यते बहुव्रीहिः समासः। किन्तु सर्वत्र अन्य पदार्थस्य प्राधान्यं न भवति। क्वचित् उभयोः पदयोः यः अर्थः विद्यते तस्यापि प्राधान्यं भवति। यथा द्वौ वा त्रयो वा द्वित्राः। अत्र द्वित्राः छात्राः सन्ति, अर्थात् अत्र द्वौ छात्रौ अपि भवितुं शक्नुतः, अत्र त्रयः अपि छात्राः भवितुं शक्नुवन्ति। तो अत्र हो सकता है इति क्रियया सह द्विपदार्थस्यापि अन्वयः भवति तथा च त्रिपदार्थस्यापि अन्वयः भवति। उभयोः पदयोः यः अर्थः विद्यते तस्य अन्वयकारणात् अत्र उभयपदार्थस्य प्राधान्यं विद्यते, तस्मात् कारणात् अत्र द्वन्द्वः समासः स्यात्। किन्तु द्वित्रः इत्यस्मिन् पदे बहुव्रीहि समासः अस्ति, तस्मात् कारणात् उच्यते अन्य पदार्थ प्रधानः बहुव्रीहि समासः। इदानीं पंचमः अन्यः समासः विद्यते द्वन्द्व समासः। द्वन्द्व समासे उभय पदार्थस्य प्रधानता भवति। उदाहरणं हरिहरौ, हरिश्च हरश्च इति हरिहरौ। हरिहरौ गच्छतः, हरि और हर भगवान विष्णु एवं भगवान शिव जाते हैं। अत्र ध्यानं ददातु, जाते हैं इति क्रियया सह भगवान भगवतः विष्णोः अपि अन्वयः भवति, भगवतः शिवस्यापि अन्वयो भवति, उभयोः अन्वयः भवति। तस्मात् कारणात् उभय पदार्थयोः प्राधान्यं गच्छति, उभय पदार्थयोः प्रधानता विद्यते। तस्मात् कारणात् हरिहरौ इत्यत्र कः समासः इति प्रश्ने सति निसंकोच रूपेण वयं वक्तुं शक्नुमः यत् हरिहरौ इत्यत्र द्वन्द्व समासः विद्यते। शिवकेशवौ वागर्थौ इत्यत्रापि द्वन्द्व समासः। किन्तु द्वन्द्व समासस्य द्वौ भेदौ विद्येते। एकः भेदः अस्ति इतरेतरयोगद्वन्द्वः, तथा द्वितीयः भेदः विद्यते समाहारद्वन्द्वः। इतरेतरयोगद्वन्द्वसमासे उभयोः पदार्थयोः प्रधानता भवति, किन्तु समाहारद्वन्द्वसमासे समुदायस्य प्रधानता भवति, समाहारस्य प्रधानता भवति। तस्मात् कारणात् यत्र समाहारद्वन्द्वसमासः भवति येषु उदाहरणेषु समाहारद्वन्द्वसमासः विद्यते, यथा पाणिपादं, दन्तोष्ठम् इत्यादीनि समाहारद्वन्द्वसमासस्य उदाहरणानि इतरेतरयोगद्वन्द्वसमासस्य कृते प्रत्युदाहरणानि सन्ति। तस्मात् एव उच्यते प्रायेण उत्तरपदार्थप्रधानः द्वन्द्वः पंचमः। अत्र मम विषयः समासः, समासभेदाश्च समाप्तिम् एति। धन्यवादः।